ॐ सन्नो मित्रः संवरुण सन्नो भवत्वर्यमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः ॐ या श्रीः स्वयं सुकृतिनां लक्ष्मी पापनां कुटर्यां हृदेषु बुद्धि श्रद्धा सतां कुलजन् प्रभवस्य लज्जातां त्वां नतास्म परिपालय देवी विश्वम् परिपालय देवी विश्वम् परिपालय देवी विश्वम् ॐ मानतो केतनये मान आयुखिमानो गोखुमानो अस्वे खुरीरीख मानो वीरानो द्रभामिनो वाधिरे विक्मन्ता सदमित्वा हवामहे ॐ पवित्रेस्थो वैष्णव्यो सवितुर्वः प्रशव उत्पूनाम्यच्छिद्रेण पवित्रेण सूर्यस्य रश्मिभिः तस्य ते पवित्रपते पवित्रपूतस्य यत्काम पुनेतच्छकेयम् ॐ केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः ॐ भूर्भुवः ॐ स्वः ॐ महः ॐ जनम् ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गोदेवस्य धीमहि धियो यो प्रचोदयात्। ॐ आनो भद्रा क्रतौ जन्तु
દેવાનો જથા સદામિદાવૃધે આસન્ન પ્રાયો રક્ષિતારો દિવે દિવે દેવાનાં ભદ્રા સુમતિરુજોયતાં દેવાનાગું રાતિરભિનો નિર્વર્તતાम् દેવાનાગું સકાખ્યમુપસેધિમાં વયં દેવાનાયુઃ પ્રતિરન્તો જીવસે તાન પૂર્વયાનિ વિદાહુમહે વયં ભગમિત્રમદિતિन्दક્ષમત્રિધम् અર્જમણં વરુણગું સોમમસ્વિના સરસ્વતીઃ નઃ શુભગામયસ્કરત તન્નો વાતો મયો ભુવાતુ ભેખયन्तન્માતા પૃથિવી તત્પિતાદ્યહું તદગ્રાવાણા સોમસૂતો મયો ભુવस्तदश्विना ત્રેણુતન્ધિષ્ણ્યાજુવम् તમીશાનં જગત તથોખસ્પતિન્ધિયञ्जिन्वमवशे ભૂમહે વયम् ઉઘાનો જથા વેદસામ સદવૃદ્ધિરક્ષિતા પ્રાયુરપ્ત સ્વસ્તયે ॐ स्वतेन इन्द्रो वृद्धत्रवाः ॐ स्वतेन इन्द्रो वृद्धत्रवाः स्वतेन पूषा विश्ववेदाः स्वतेन ताक्ष्योरिष्टनेमिः स्वतेन बृहस्पतिर्ददातु ॐ प्रेकरश्चामरुतः प्रेष्णीमातरः शुभञ्जावानो विदथे खुग्जग्मय अग्निजिह्वामनवः सुरचक्षुषो विश्वेनो देवा अवशागमनिह भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्जत्रा स्थिरैरङ्गे तुष्टुवागुं सतनुर्वीर्यमसेमहि देवहितं जदायुः शतमेनो शरदो अन्तिदेवा यत्रा नश्चक्राजरसन्तानूनां पुत्रासो यत्र पितरो भवन्ति मा नोमधारिरिखतायुगन्तो आदितिथ्योरदितिरन्तरिक्षमदितिर्माताथ पित्राथ पुत्र विश्वे देवा अदिति पञ्चजना अदिति जातमदिति जनित्वम् ॐ दहु शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरावः शान्तिरुद्रय शान्तिः वनस्पतय शान्तिर्षुदेव शान्ति ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि जतो यत समीहसे ततो नो अभयं कुरु सन्ना कुरु व्रजाभ्यो भयन्नः वसुभ्यः ॐ शान्तिः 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 सुशान्तिर्भवतु सर्वारेषु शान्तिर्भवतु श्रीमन्महागणाधिपतये नमः श्रीगुरुभ्यो नमः श्रीपरमगुरुभ्यो नमः श्रीपरमेश्वरगुरुभ्यो नमः श्रीसुदेवताभ्यो नमः श्रीगुरुदेवताभ्यो नमः श्रीगणादेवताभ्यो नमः श्रीस्थानदेवताभ्यो नमः वादुदेवताभ्यो नमः वाणीहिरण्यगर्भाभ्यां नमः
लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः सजीपुरन्दराभ्यां नमः नवग्रहदेवताभ्यो नमः मातृपितृचरणदेवताभ्यो नमः पितृदेवताभ्यो नमः सर्वेभ्यो देवेभ्यो नमः सर्वतीर्थदेवताभ्यो नमो नमः निर्विघ्नमस्तु पुण्यं पुण्याहं दीर्घमायुरस्विते भवन्तो ब्रुवन्तु पुण्यं पुण्याहं दीर्घमायुरस्तु ॐ हरिः ॐ श्री गणपति लक्ष्मीनारायण दत्तात्रेय श्री बालकृष्ण श्री शालिग्राम श्री शिवलिंगे सुगंधि अभिषेक सह स्तोत्रं पाठ स अभिषेक मम मन आत्मा चित्त बुद्धि हृदय तथा प्राप्ति हेतु अर्थे यजमान मने शांति उपद्रव शांति प्राप्त्यर्थे यजमान हृदय शांति स्थापनार्थे पूजनम् अहं करिष्ये। ॐ श्री गणेशाय नमः श्री गणेशाय नमः श्री गणेशाय नमः श्री गणेशाय नमः श्री गणेशाय नमोस्तुते। अष्टगन्धं जलम् करिष्ये। प्रथम अभिषेक श्री गणाधिपति प्रीत्यर्थे। ओम भूर्भुवस्सुः श्रीमन्महागणाधिपति देवताभ्यो नमः। ओम वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। ओम नमः तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरेरपि सुमुखश्चेकदन्तश्च कपिलो गजकर्णकलम्बोदरश्च विकटो विघ्ननाशो विनायक धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननम् द्वादशैतानि नामानि पठेत शृणुयादपि। विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटे चैव विघ्नं तस्य न जायते। शुक्लाम्बरधरं देवं शशिवर्णचतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्नोपशान्तये। जपेद गणपति स्तोत्रं षडभिमासे फलं लभे संवत्सरेण सिद्धिं च लभते नात्र संशय। श्रीमन्महागणाधिपति देवताभ्यो नमो नमः। श्री नवग्रहदेवाय नमः।
ॐ जपाकुसुम सङ्कासं काशपेयमहारुतिं तमोरिन्धरभावनं प्रणतोऽस्मि दिवाकरम् ॐ दधिशङ्खतुषाराभं क्षीरोदार्णवसम्भवम् नमामि सासिनं सोमं शम्भो मुकुटभूषणम् ॐ धरणीगर्भसम्भूतं विद्युतकान्तिसमप्रभं कुमारं सखीहतं तं मङ्गलं प्रणमाम्यहम् प्रियङ्गुकलिकाश्यामं रूपेणाप्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम् देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिबुधं त्रिलोकेशं तं नमामि बृहस्पतिम् हेमकुन्दमुनालाभं नित्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामादण्डसम्भुतं तं नमामि शनैश्वरम् अर्धकार्यमहावीर्य चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम् फलादुसङ्काशं तारकाग्रहमस्तकं रुद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहं नवग्रदीर्घाभ्यो नमः ॐ ऐं ह्रीं क्लीं श्रीभगवती महादेवी लक्ष्मी शक्ति सती माते नमोऽस्तु ते ॐ ऐं ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजाम् चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो ममावह ॐ ऐं ॐ ह्रीं ॐ ताममावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम् ॐ ह्रीं ॐ श्रीं ॐ अश्वापूर्वारथमद्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपहयै श्रीमां देवी जुषताम् ॐ श्रीं ॐ क्लीं ॐ काशस्मितां हिरण्यप्रकारामाद्रां ज्वलन्तीं तौतां तर्पयन्तीं पद्मेथितां पद्मवर्णां तामिहोपहये श्रियम् ॐ क्लीं ॐ वद वद ॐ चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मी मे नश्यतां तां मुनिम् ॐ वद वद ॐ वाग्वादिनी ॐ आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षो अथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्यलक्ष्मीः ॐ वाग्वादिनी ॐ ऐं ॐ उपेतु मां देवसखः कीर्तिश्च मणिनाथः प्रादुर्भूतोऽस्मि सुराष्ट्रे अस्मिन् कीर्तिं मुक्तिं ददातु मे ॐ ऐं ॐ सोमं श्रुतिपाशामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वानिर्णुद मे गुहात् ॐ शौं ॐ हंसः ॐ
गन्धद्वारां दुरादर्शा नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपये श्रियम् ॐ शौं ॐ हंसः ॐ गन्धद्वारां दुरादर्शा नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपये श्रियम् ॐ शौं ॐ आं ॐ मानसः काममाकुलिं वाचः सत्यमेव सत्यमसीमहि पशूनां रुक्मनस्य मयि श्रियः धृतां यशः ॐ आं ॐ ह्रीं ॐ करदमेन व्रजाभूता मयि शम्भवकरदमं श्रियं वासय मे कुले मातरं पद्ममालिनीम् ॐ ह्रीं ॐ क्रों ॐ आपः सुजन्तु स्निग्धानि चिकलिता वसमे गुहि नीचा देवी मातरं श्रियं वासय मे कुले ॐ क्रौं ॐ क्रीं आद्रायः करिणीं यष्टिं सुवर्णाम् हेममालिनीं सूर्यां हिरण्यमयीं लक्ष्मीं जातवेदो ममावह ॐ क्रीं ॐ त्रीं ॐ आद्रापुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्यमयीं लक्ष्मीं जातवेदो ममावह ॐ स्त्रीं ॐ काममावह जातवेदो लक्ष्मीमनपगामिनीम् यस्यां हिरण्यं प्रभुतं गावो दास्यो स्वान्विन्द्रियपुरुषाणः ॐ हुं ॐ स्वाहा ॐ यः शुचिः व्रतो भूत्वा जुहुयादाज्यमन्वहं सूक्तं पञ्चदशर्च श्रीकामशततं जपेत् ॐ स्वाहा ॐ ऐं शौं क्लीं ॐ ऐं शौं क्लीं ऐं ह्रीं श्रीं क्लीं वाग्वादिनी ऐं शौं हंसः आं ह्रीं क्रौं क्रीं स्त्रीं हुं स्वाहा महादेवी महालक्ष्मी शक्ति सरस्वती भवानी भुवनेश्वरी नमो नमः विष्णवे नमः ॐ औषधे चिन्तयेद विष्णुं भोजने च जनार्दनं शयने पद्मनाभं च विवाहे च प्रजापतिम् युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमम् नारायणमतनुत्यागे श्रीधरं प्रियसङ्गमे दुःस्वप्ने स्मर गोविन्द सङ्कटे मधुसूदनं कानने नारसिंह च पावके जलसायिनं जलमध्ये वराहं च पर्वते रघुनन्दनं गमने वामन चैव सर्वकार्येषु माधवम् ॐ नमो भगवते वासुदेवाय श्रीदत्तात्रेयाय नमो तुते ॐ इदं विष्णुविचक्रमे त्रेधानि ददे पदं शम्भुडमस्य पाङ्गुरी स्वाहा त्रिणीपदा विचक्रमे विष्णुकपादाभ्यः अतो धर्माणि धारयन् तद्विष्णोः परं पदं सदा पश्यन्ति शूरय देवी वचक्षुराततम् ॐ नमो भगवते दत्तात्रेयाय स्मरणमात्रसन्तुष्टाय महाभयनिवारणाय महाज्ञानप्रदाय चिदानन्दात्मने भालोन्मतविशाचवेशाय महायोगिनवधूताय अनसूयानन्दप्रदनाय अत्रिपुत्राय ॐ भवबन्धविमोचनाय आमसादिसाधनाय ह्रीं शरीरपुरिदाय क्रमसाधकर्षणाय एं वाक्प्रदाय क्लीं जगत्त्रयवशीकरणाय सो सर्वमनुक्षपणाय
श्री महासंप्रदाय ब्रह्ममंडलाधिपतिपदाय राम चिरंजीवी वसट वसीकुरु वसटाकर्षयाकर्षय हूँ विद्वेषय फट उच्चाटे तट तंबई खे मारे नम संपन्नाय स्वाहा पोषय परमंत्र परयंत्र परतंत्र सिंधि ग्रहार निवारे व्याधि विनाश दुख हर दारिद्र देहम पोषय चित्तम तोषय हरमंत्र स्वरूपाय सर्वंत्र स्वरूपाय सर्वतंत्र स्वरूपाय सर्वबल स्वरूपाय ओम नमो महासिद्धाय स्वाहा ओम नारायणाय नमो नमः हरि ओम सहस्रशिरेखा पुरुषः सहस्राक्ष सहस्रपात् सभूमिगुं सर्वतत्प्रीत्वा तिष्ठदशाङ्गुलम् पुरुष एवेदगुं सर्वजतभूतं यच्च वाव्यम् भूताम्रे तत्त्वशेषानो जदन्नेनातिरोहति एतावानस्य महिमातो ज्यायाश्च पुरुषः पादोश विश्वाभूतानि त्रिपादश्यामृतं दिवि त्रिपादर्ध्व उदे पुरुषः पादोषेहा भवत्पुनः ततो विभं यक्रामत्सासनानसने अभि ततो विराडजायत विराजो अधिपुरुषः स जातो अत्यरिच्यत् पश्चात् भूमिमथो पुरः तस्माज्ज्ञा सर्वभूतः सम्भ्रेतं प्रेखराजम् असुता चक्रे वायव्यानारण्यग्राम्यश्च ये तस्माज्ज्ञा सर्वभूतरिचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मादजुस्तस्माज्जायत तस्मादस्याजायन्त ये केचो भयादतः गावो हजगिरे तस्मादस्माजाता अजावयः तञ्जज्ञम्बरे हि किं प्रोक्षन् पुरुभञ्जातमग्रतः तेन देवा अयजन्त साध्यारेकयश्च ये यत्पुरुखं यददोः कतिधाव्यकल्पयन् मुखं किं शासित किं बाहु किमुरुपादा उच्यते ब्राह्मणोशमुखमासिद बाहुराजनिक्रीतः ऊरुतदस्य च त्रिशः पदभ्याङ्गुं सुदृ अजायत चन्द्रमा मनसो जातचक्षुः सूर्यो अजायत श्रोत्रादवाविषप्राणश्च मुखादग्निरजायत नाभ्या आसिदन्तरिक्षगुं शेष्णोधौ समवर्तत पदभ्यां भूमिदिशः श्रोत्रा तथा लोकार कल्पयन् यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तोऽस्यासिदाज्यं ग्रीष्म इद्मः शरद्दविः सप्तास्यासन् परिदयत्रिः सप्त समिधः कृताः देवा जयन्तनवान अबदन्नन् पुरुषं पशुम् यज्ञेन यज्ञमयजन्त देवतानि धर्माणि प्रथमान्यासन् देहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः ॐ हरिः ॐ पुरुषोक्तम् ॐ शिवाय नमोस्तुते ॐ सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् पूजनीया महाकालमोकारं ममलेश्वरम् परल्यां वैद्यनाथं च डाकिन्यां भीमशङ्करम् सेतुबन्धे तु रामेशं नागेशं दारुकावने वाराणस्यातु विश्वेशं
त्र्यम्बकं गौतमी तटे हिमालये तो केदारं दुसूणेशं शिवालये एतानि ज्योतिर्लिङ्गानि प्रातः सायं पठे नर सप्तजन्मकृतं पापं स्मरणेन विनश्यति। ॐ भव सर्वरुद्र ईशान पशुपतिदेवाय नमः। श्रीकृष्णाय नमः। श्री भगवान ऊर्ध्वामूलमदः शाखमश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यतं वेद स वेदवित् अधश्चोर्ध्वप्रसूता दश शाखा गुणप्रवृद्धा विषयीप्रबाला अधश्च मूलाननुसन्ततानि कर्मानुबन्धिनि मनुष्यलोके न रूपं शेतदुपलभ्यते नान्तो न चादिनि च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलं शङ्खछत्रेन्द्रेण चित्वा ततपदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसूता पुराणी निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनियुक्तकामा द्वन्द्वे विमुक्ता सुखदुःखसङ्गे गच्छन्तमुडापदं ययं ततः न तद्भासयते सूर्यो न शताङ्को न पावक यद् गत्वा न निवर्तन्ते तद्धाम परमं मम ममेवासो जीवलोके जीवभूतसनातनमनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्तक्रामतीश्वरः गृहीत्वेतानि संयाति वायुगन्धानि वा स्यात् श्रोत्रं च सुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामतब्धितं वापि भुजानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुष यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवतितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त चेतस यदादित्यगतं तेजो जगद्भासयदखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजोविति मामकम् कामविषय च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधि सर्वाः सोमभूत्वा रसात्मक अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तपचामन्यं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिज्ञानं पोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकुद्वेद विदेव चाहं द्वाविमो पुरुषो लोकेऽक्षरश्चाक्षरेव च क्षर सर्वाणि भूतानि कुटस्थो अक्षरुच्यते उत्तमः पुरुषोऽन्यपरमात्मदुदायत यो लोकत्रयमाविश्य विवर्त्य व्यय ईश्वर यस्माक्षरमतीतो अहमक्षरादपि चोतम् अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेव सम्बुडो जानाति पुरुषोत्तमं स सर्वविद भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रमिदमुतमया नद एतद्भूत्वा बुद्धिमान् स्यात् कूटकूटस्य भारत ॐ क्लीं कृष्णाय नमः नारायणाय नमः गोविन्दाय नमो नमः ॐ श्रीशालिग्रामदेवताभ्यो नमः गंगा सिंधु सरस्वती च यमुना गोदावरी नर्मदा कावेरी सरयू महेन्द्रतनया चर्मणीवती वेदिका तीव्रावेद्रवती महासूर्णदी ख्यात्या गण्डकी पूर्णा पूर्णजले समुद्रसिन्धां कुर्यात् सदा मङ्गलं शुद्धोदक स्नानं समर्पयामि ॐ भूर्भुवः स्वः श्रीकृष्णवासुदेवाय नारायण परमात्मने नमः। ॐ नारायणाय नमः। शालिग्रामदेवताभ्यो नमोऽस्तु ते। ॐ
नारायण नारायण नारायणायै नमो नमः। इति श्रीगणपति श्रीलक्ष्मीनारायण दत्तात्रेय शिव श्रीबालकृष्णपूजनमभिषेकं श्रीकृष्णार्पणमस्तु। ओम। पूजन, आराधना, अभिषेक देखने वाले, सुनने वाले को मन की शांति मिले, तन की स्वस्थता, चित्त की विशुद्धि प्राप्त हो।